ଜୟ ଜଗନ୍ନାଥ ଆଜ୍ଞା। हरे हरे बोला, हरे हरे बोला, हरे हरे बोला, हरे हरे बोला, हरे हरे बोला। आए महाप्रभु। हरि बोला, हरि बोला, हरि हरि बोला। भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, श्रीरङ्गैस्तुष्टुवाग्गुंसस्तनूभिः व्यसेमहि देवहितं ददायुः। सदमिन्नो शरदो अन्ति देव जतरा नः जरसन्तनूनाम पुत्रासो यतरा पितारो भवन्ति मानो मधिया देवी कतर्जुगन्तोः अदिर्तिभ्योर अदिति अन्तरिक्षियामदिर्ति माता सपीतन्ति ब्रह्म शान्ति सर्वज्ञ शान्ति शान्तिरेव शान्तिः साम शान्तिरेव। ॐ नमस्ते ब्रह्मण्यवपुरोत नमः, बाहुभ्यामुदते नमः, जाते रुद्रशिवा तनोरघोर पापकाशिनी तया नस्तनुसन्तमया गिरिसन्ताभिचाकशिः जामि कुञ्जिरिसन्तहस्ते विभक्त्यस्तवे शिवां गिरिप्रदागुं कुरु मा पुरुषं जगत शिवेनं वचसा त्वां गिरिशास्ता वदामसि यथा नः सर्वाणि जगदस्मद् सुमनाः असता अध्यवोचदधिवक्ता प्रथमो दिव्यभीषक ऐशान्यं जयोजन्यो धरातिः पराशिवा असो यस्ताम्र अरुण उत बभ्रु सुमङ्गलः जैतैनग्नो रुद्र अभितो दिक्षु प्रत सहस्रवेशास्यानुसङ्गति जाते हस्ते यमुदिति बहुवते हनोः मयात्मा वृणतस्तमैकमया परिभुजः परिते खन्नो तते कुदे निसर्जासन्नामपशिवः सुमना भव। नमस्तो आयुधाय न तताय तव विष्णवे।